ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 13 श्लोका 2। स मायावी विष्णुः स मायावी विष्णुः हरति भवदीयां वसुमतीं स मायावी विष्णुः हरति भवदीयां वसुमतीं स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किम् किमिदमिति तेन तेनाभिगदितः प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः प्रभो कष्टं किमिदमिति तेनाभिगदितः स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः। नदन् क्व असौ इति नदन् क्व असौ इति नदन् क्वासविति स मुनिना दर्शितपथः नदन् क्वासविति स मुनिना दर्शितपथः नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरम् उद्यन्तम् उदगात् भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् स मायावी विष्णुः हरति भवदीयां वसुमतीं
प्रभो कष्टं कष्टं किमदमिति तेनाभिगदितः नदन् क्वासौ क्वास विति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् समायावी विष्णोर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वास विति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात्